अथातो रुद्रस्थानार्चनाभिषेकविधिं व्याख्यास्यामः। आदिदैवतीर्थे स्नात्तोदेत्तशिशुप्रेतो ब्रह्मचारी शुक्लवास पश्चिन्मुखं स्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, वाक्योरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेत, कर्णयोरश्विनौ तिष्ठेत, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवाशङ्करौ तिष्ठेत, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निज्वालामाला पर्वतस्तिष्ठतु, सर्वे शृङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तु, मां रक्षन्तु। ये साम्ब परमेश्वर सर्वे तत्रैजमानगौ रक्षन्तु। ॐ अग्र्मे वाचश्रिताः वाग्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रिताः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुश्रिताः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे रेतसि स्थिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिता शरीरं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसस्कृताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रिताः बलं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्धि श्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनरागोतमागात् वैश्वानरो अन्नस्तिष्ठः समृद्धस्य गोपाः इति लिङ्गानि अङ्गानि अङ्गानि संवृज्य आत्मा वहन्त्वरयस्य चेतसः श्वेतैरश्वैः सह केतुमद्भिः वाताजवैर्बलवद्भिर्मनोजवैराजाय शीघ्रं मम हव्याय शर्वोम् मण्डलान्तर्गतं हिरण्मयं व्राजमानवपुषं शुचिस्मितं चण्डदीतिमखण्डविग्रहं चिन्तयेन् मुनिसहस्रसेवितं शङ्करस्य चरिताकथामृतं पार्वती राजराजेश्वर गुणानुकीर्तनं नीलकण्ठ तव पादसेवनं सम्भवन्तु भक्तानां जन्मजन्मनि स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत्त्वं शान्तिभावेन लिङ्गेऽस्मिन् बिम्बेऽस्मिन् सन्निधिं कुरु आवाहिता स्थापिता अवकुण्ठिता प्रसीद प्रसीद स्थिरासनं कुर्वन्तु ध्यायामि आवाहयामि यमसिंहासनं पाद्यं वर्ग्यम् आचमयम् उपचारिकस्नानम् आपोहिष्ठामजोपवस्थानवूर्जे दधातन महेरणालचक्षसे योगशिवतमोरसस्तस्य भाजते हरः उषतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयारिन्वथ आपो जनयथा जनः नन्दीश्वर ध्यानं करिष्ये यस्तु शृङ्गस्य वृषभः कल्याणो द्रोण आहितः कारुशीवल प्रकारेण वृषभेण यजामहे वृषभं आसभानानां सबत्नानां वृषासहिं हन्तारं शत्रूणां कृतिविराजं गोपतिङ्गवान् तीक्ष्णशृङ्गाय विद्महे वेदपादाय धीमहि तन्नो वृषभः प्रचोदयात् नन्दी वृषभेश्वराय नमः सर्वत्र नमस्काराणि समर्पयामि।
ఓం పంచామృతస్నానం కరిష్యే ఆప్యాయస్వేతి గో క్షీరం ఆప్యాయస్వ సమేతుతే విశ్వతస్తోమపుష్టియం భవావాజస్య సంగతే పయ పృథివ్యాం పయ ఓషధేషు పయో దివ్యంతరిక్షే పయోధా పయస్వదే ప్రతిశస్తంతు మహ్యం స్వామినే నమః పయస్నానం సమర్పయామి. ఓం దధిగ్రావణ్ణా అకారశస్య వాజినః సురభినో ముఖాకరత్ప్రణ ఆయోగంషితారిషత్ స్వామినే నమః దధిస్నానం సమర్పయామి. ఓం ఘృతం మిమిక్షరే ఘృతమస్త్యజో నిర్ఘృతే శ్రితో ఘృతమవస్య ధామ అనుష్వధమావహమాతయస్వ స్వాహా కృతం వృషభవక్షి హవ్యం స్వామినే నమః ఘృతస్నానం సమర్పయామి. ఓం మధుమాతారుతాయత మధుక్షరంతి సింధవః మాధ్వీర్నః సంతోషధీః మధునక్తముతోషసి మధుమత్పార్థివకుంరజః మధుద్యౌరస్తనః పితా మధుమాన్నో వనస్పతిర్మధుమాకుమస్తు సూర్యః మాధ్వీర్గావో భవంతు నః స్వామినే నమః మధుస్నానం సమర్పయామి. ఓం స్వాదుపవస్వ దివ్యాయ జన్మనే స్వాదురింద్రాయ స్వహవేతు నామ్నే స్వాదుర్మిత్రాయ వరుణాయ వాయవే బృహస్పతయే మధుమాం అదాభ్యాః స్వామినే నమః శర్కరా స్నానం సమర్పయామి. ఫలోదక స్నానం యా ఫలనీర్యా అఫల అపుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్తానో ముంచంతగహసః స్వామినే నమః ఫలోదక స్నానం సమర్పయామి. ఇక్షుఖండరస స్నానం కరిష్యే. ఓం పుష్పావతే ప్రసూవతే ఫలినీరఫల ఉత అశ్వాయువ సజిత్పరేర్విరుధః పార విష్ణవః ఓషధయః సంవదంతే సోమేన సహ రాజ్ఞా యస్మై కరోతి బ్రాహ్మణస్తగం రాజన్ పారయామసి స్వామినే నమః ఇక్షుఖండరస స్నానం సమర్పయామి. హర నమః పార్వతీపతయే హర హర మహాదేవ శంకర భగవాన్ కీ సుబ్రహ్మణ్యేశ్వర మహారాజ్ కీ. అష్టమే కామష్టమే సౌమనష్టమే భద్రంష్టమే శ్రేయష్టమే వస్యష్టమే యశష్టమే భగష్టమే యంతాచమే ధత్తాచమే క్షేమష్టమే ధృతిష్టమే విశ్వంచమే మహష్టమే సంవిచ్చమే సూష్టమే ప్రసూష్టమే శీరంచమే లయష్టమరుతంచమే మృతంచమే యక్ష్మంచమే నామయక్షమే జీవాతుష్టమే దీర్ఘాయుత్వంచమే నమిత్రంచమే భరించమే సునంచమే శయనంచమే శోషాచమే సుదినంచమే. ఓం శాంతి శాంతి శాంతి. उत्तरतः चंडीश्वराय नमः शिवनिर्माल्यम् उत्तरे विसृजेत्. ओं नमो भगवते रुद्राय. ओं नमस्ते रुद्रवन्यव उतो धैषवे नमः. नमस्ते नस्तु धन्वने बाहुभ्यामुत ते नमः. या धैषः शिवतमा शिवम् बभूवते शिवा शरव्याया तवतया नो रुद्रमृडय. या ते रुद्र शिवा तनोरघोरा पापकाशिनी तनुभाषन्तमया गिरिशन्ताभिचाकशीः यामिषङ्गिरिशन्तहस्ते विदर्शस्तवे शिवाङ्गिरित्रताम् कुरु माहिकं पुरुषं जगत्. शिवे नमतसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुं सुमना असत्. अध्यगोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेकश्च सर्वान् सर्वाश्रयातु धान्याः. असो यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः. ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेडईमहे. असो यो वसर्पति नीलग्रीवो विलोहितः. उदैनं गोपा अदृशन्नदृशन्नुदहार्यः. उदैनं विश्वा भूतानि सदृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीधुषे. अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नवः. प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्याम्. याश्च ते हस्तैषवः पराता भगवो वप. अवदत्य दधुस्त्वगुं सहस्राक्षशते शुधे. निशीर्य शल्यानां मुखा शिवो नः सुमना भव.
विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्व निषङ्गतिः याते तन्मे धृष्टमहस्ते धनुः तयास्मान् विश्वतस्तव यक्ष्मया परिभुजा नमस्ते अस्मायुधाय नातताय धृष्णवे उभाभ्यामुदने नमो बाहुभ्याम् तव धन्वने हरिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अथो यदिषुधिस्तवारे अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय प्रियं त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय श्रीमते पतये नमो नमो बभ्युषाय विद्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृस्रवीताय तावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघातुं सद्भ्यो पुष्णतां पतये नमो नमो सिमभ्यो नक्तं चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुवद्भ्यो धन्वाभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्धन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निशालेभ्यश्च वो नमो नमः ईशकृभ्यो धन्वकृभ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः
नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कमर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो वीरुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीघ्राय च नमः ्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुभ्याय च हरण्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने धिमने च नमस्ते क्षेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वर्ष्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः धीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तेभ्याय च कूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च फेर्याय च नमः स्थित्याय च प्रभाष्याय च नमः हिरण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्याय च सूर्याय च नमः पर्ण्याय च पर्णसज्जाय च नमो मधुरमाणाय च बिभ्रते च नमः आखिलते च प्रखिलते च नमो मत्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्केभ्यः द्रापे अन्नसस्पते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो देशां किञ्चनाममते याते रुद्रशिवा तनुः शिवा विश्वाः भेषजी
शिवा रुद्रस्य भेषजीतयानो मृडजीवसे इमागुं रुद्राय तवसे कपद्दिने शयद्वीराय प्रभरामहे मतिम् यथा दशमसद्विपदे चतुष्पदे विश्वं ग्रामे अस्मिन्ननातुरम् मृडालो रुद्रोतनो मयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धकं मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभाविको वधेर्हविष्वन्तो नमसा विधेमते आराक्ते गोघ्रभुतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिचदेव ब्रूह्यथा च न शर्म यच्छद्विबर्हाः सुहिष्टुतं गर्तसदं युवान् मृगन्न भीममुपहत्तुमुग्रम् गुणाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवमन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायाः अवस्थिरामघवध्यस्तरश्वमेध्वस्तोकायतनयाय मृडय मेधुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं व्यघ्रदागहि विगिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव पन्तुकाः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्तर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवाश्चिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये मन्येषु विविध्यन्ति पात्रेषु पिबतु जनानि ये पथां पथिरक्षय ऐलभृताय युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो हस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्तेन मृणयन्तु तेन विश्वो यश्च नो स्थितं भोजं भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमावृतान् यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वाभुवनादिवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन्वायो विश्वस्य क्षयनिधेशजस्य यक्ष्वामहेशो मनसाय रुद्रं नमो धृदेवमसुरं ध्रुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षणः एते सहस्रमयुतमुपासा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा
प्राणानां ग्रन्थिरधिरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो यजमानस्त सर्व अपमृत्युर्नश्यतु आयुर्वर्धत दीर्घमायुः चन्दनं च महापुण्यं पवित्रं पापसंहरम् आपदाहरते नित्यं लक्ष्मीवर्धनमुत्तमम् स्वामिने नमः अभिषेकचन्दनं समर्पयामि अमृतनैवेद्यं दर्शयिष्ये ओम प्राणमपानं ध्यानमुदानकं समानं भाजवे सत्योजात वामदेव घोर तत्पुरुष ईशान पंचारुषेय देवताभ्यो नमः अमृतनैवेद्यं दर्शयामि प्राणायापानाय व्यानाय उदानाय समानाय परब्रह्मणे स्वाहा नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः अतगं सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् हर नमः पार्वतीपतये हर हर महादेव शंकर भगवान की अंजनेय वरद गोविंदा गोविंद सुब्रह्मण्येश्वर कृत्तिका नक्षत्राधिपति भगवान की ओ जातवेदसे सुनवा वसोम मराती यतो निदहाति वेदः सदः परशरति दुर्गाणि विश्वानावे वसन्धं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानं यो अस्मान् स्वस्तिभिर् दुर्गाणि विश्वा ओष्टपृथ्वी बहुलान उर्वी भवातोकायतनयाशय्योः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्नरावादुरितादिपशि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविताम् हृदराजं सामानमुग्रमग्निगुं हुवेम परमा सधस्ताद् सनः परसदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः रत्नोषिकमीड्यो अद्धरेषु सराच्छहो दानव्यष्टुषसि स्वाञ्चाग्ने तदुमं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमनितो निषिक्तन्तवेन्द्रविष्णोरनु सञ्चरेम नागस्य पृष्ठमभि संवसानो वैष्णवीं लोकयमानेता ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु भाङ्गिरः निर्वाजेभिरागतम् राजश्च मे प्रसवश्च मे प्रजतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रुतिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महाधीतं च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च ओजश्च मे आयुश्च मे जरा च आत्मा च मे तनु च मे शर्म च मे भर्म च मे इन्द्रियाणि च मे स्थानि च मे च मे शरीराणि च मे जैष्ठ्यं च आधिपत्यं च मे मञ्जुश्च मे भामश्च मे मश्च मे भश्च मे देवा च मे महिमा च मे प्रतिमा च मे भस्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे स्कृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे
सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे क्षीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुश्च मे भरिञ्च मे सुगञ्च मे शमनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे सुमृदा च मे पयश्च मे रसश्च मे घृतञ्च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मे क्षिश्च मे बृहश्च मे यवाश्च मे माशाश्च मे धिराश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियंकाश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे प्रभुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च आपश्च मे वीरुदश्च मे औषधयश्च मे कृष्णभज्यञ्च मे कृष्णभज्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे शिरो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अंतरिक्षं च म इन्द्रश्च मे इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगोंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागोंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्राश्च मे दिग्राह्याश्च म ऐन्द्राग्न्यश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थिवतश्च मे हार्योधनश्च मे युद्धश्च मे बर्हिश्च मे रेधिश्च मे कृष्ण्याश्च मे श्रुतश्च मे चमसाश्च मे ग्रावाणश्च मे उपरवाश्च मे धिषमणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभुज माधवलीगश्च म आग्नेयेद्धं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अमृतश्च मे स्वगाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरी दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे अतुश्च मे व्रतं च मे होरात्रयोर्दृष्ट्या बृहद्रथं धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे दिग्गवाच्च मे दिग्गौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवाच्च मे तुल्यौही च मे पश्चवाच्च मे पश्चौही च म उक्षा च मे वसा च मर्षभश्च मे खड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम पानो ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन
यज्ञेन कल्पतागस्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्च बीजश्च क्रतुश्च सूर्यश्च मूर्धा च व्यष्टिश्चान्त्यायनश्च यश्च भुवनश्च भुवनश्चाधिपतिश्च इदाने बहोर्मनुर्यज्ञनीर्बृहस्पतिरुद्धामग्निसगंसि सद्विश्वे सोक्तवाच पृथिवीमातर्मामाहिगंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेर्देवेभ्यो यासगंसुश्रूषेण्यां मनुष्येभ्यस्तम्बा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः नागदानां समस्तभक्तानां नानागोत्राणां नानानामानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य अष्टैश्वर्य प्रसाद बल सिद्ध्यर्थम् ओंकार मंत्र संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः नमस्ते देव देवेश नमस्ते परमेश्वर नमस्ते वृषभारूढ़ नकाराय नमो नमः महादेवं महात्तारं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः वाहनं वृषभोजस्य वासुकी कंठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः हर नमः पार्वतीपतये हर हर महादेव सर्वेषां भक्तानां क्षेमायुरारोग्यप्रसादसिद्ध्यर्थम् अभिषेकपूजानन्तरं यथाशक्ति अर्चनं करिष्ये ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं क्षत्रियायुधं त्रिजन्म पाप संहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्चाच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् उमया सह देवेन नन्दिवाहनमेव च भस्मलेपन सर्वांगम् एकबिल्वं शिवार्पणम् ॐ नमः शिवाय शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः शूलवाणे नमः खट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः शिवविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकंठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः ॐ श्रीकंठाय नमः ॐ शिवाप्रियाय नमः उग्राय नमः ॐ कपालिने नमः कामाहाराय नमः अंधकासुरसूदनाय नमः ॐ गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपानदये नमः भीमाय नमः परशुहस्ताय नमः मृगपाणये नमः जटाधराय नमः कैलासवासिने नमः कवचिने नमः कठोराय नमः त्रिपुरान्तकाय नमः पुरुषाङ्गाय नमः वृषभारूढाय नमः भस्मोद्धूलितविग्रहाय नमः सामप्रियाय नमः स्तुरमजाय नमः त्रयीमूर्तये नमः अनीश्वराय नमः सर्वज्ञाय नमः परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः
अभिषेक नमः यज्ञमजाय नमः सोमाय नमः वृद्धवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसे नमः दुर्धर्षाय नमः गिरीशाय नमः ओम अनघाय नमः भुजंगभूषणाय नमः भर्जाय नमः ओम गिरिधन्विने नमः गिरिप्रियाय नमः कृत्तिवासुते नमः पुरारातये नमः भगवते नमः प्रमथाधिपाय नमः मृत्युंजयाय नमः सूक्ष्मतरवे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासेनजनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः स्थानवे नमः अहिर्बुद्धिजाय नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शुद्धविग्रहाय नमः शाश्वताय नमः ओम खंडवर्षवे नमः अजाय नमः पाशविमोचनाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः अव्ययाय नमः हरये नमः पूषदन्तविदे नमः अव्यग्राय नमः दक्षाधरहराय नमः हराय नमः भगनेत्रविदे नमः अव्यग्राय नमः सहस्राक्षाय नमः सहस्रवदे नमः अपवर्गप्रदाय नमः अनन्ताय नमः तारकाय नमः परमेश्वराय नमः काशी विशालाक्षी विश्वनाथ मृत्युंजय पार्वती राजराजेश्वर परब्रह्मणे नमो नमः चंद्रशेखर भक्तार्ति भंजराजी नमो नमः महादेव समायुक्त शरीराजी नमो नमः लीला कल्पित ब्रह्मांड मंडलाजी नमो नमः चंपकाशोक पुन्नाग सौगंधि कलसत्कजाजी नमो नमः गुरुविंद मनस्त्रेणी कनत्कोटीर मंडिताजी नमो नमः आ बालगोप विदिताजी नमः सर्वानुल्लंघ्य शासनाजी नमः श्रीचक्र नगर साम्राज्ञी नमः कोटि रुद्रादि कीर्तिदाय नमः मातुलुंग भजन खेटं बिभ्रती नमः श्रीरंगनायकी नमः वैकुंठराज महिष्ठी नमः ओम श्रीरंगनगराश्रिताय नमः रंगनायकी नमः श्री भूमि सुताराध्य पदाब्जाय नमो नमः श्री चक्र नगर साम्राज्ञी श्री पार्वती राजराजेश्वरी परब्रह्मणे नमो नमः नानाविध परिमलपत्र पूजां समर्पयामि द्राविड भाषायां सुब्रह्मण्येश्वर श्लोक पठनं करिष्ये अवाराधनं शंभो तवाराधनं करचरणकृतं वा अकारजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितं वा सर्वमेव क्षमस्व जय जय करुणाब्धे श्रीमहादेव शंभो निगिराश्रित शुभदायक नीराजनमिदो नीकु अखिलामर मुनिनायक गरुधोपमिदो नीकु शंभो हर हर दारुण दारिद्र्य दहन तांबूलमिदो नीकु दारुण दारिद्र्य दहन तांबूलमिदो नीकु पारमार्थिरहित प्रदक्षिणं विदो नीकु शंभो हर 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 मंगलं गिरिजाम्बिका संगा करुणांतरंगा मदन मदहर साम्बशिवलिंगा मंगलं गिरिजाम्बिका संगा करुणांतरंगा मदन मदहर साम्बशिवलिंगा मंगलांग सुसंग वृषभतुरंगदित मातंग संगर रंगनिर्जितदनुज भव भय भंगन गंगा तरंगा मंगलं गिरिजाम्बिका संगा करुणांतरंगा मदन मदहर साम्ब शिवलिंगा नीललोहित भस्ममज पाला हर काल काला फाललोचन कलित पंजाला पालिताखिल ललित ललितालोल सद्गुण जाल करतल शूलनत परिपाल देव दयाल सुशील जय जय मंगल गिरिजाम्बिका संगा करुणांतरंगा मदन मदहर साम्ब शिवलिंगा चंडिका प्रिय चंड भुज दंडा राकेंदु मंडल मंडिता प्रकृति चंडिका प्रिय चंड भुज दंडा राकेंदु मंडल मंडिता प्रकृति దండడిండి మఢమురునాథమజాండ భాండము నిండ నిండగా చండతర శంఖము మ్రోగన ఖండ తాండవలీల కల్పుమ మంగళం గిరిజాంబిక సంగా కరుణాంతరంగా మదన మదహర సాంబ
यक्ष रक्षित कक्ष श्रित पक्ष दक्षाधरक्षर रुक्ष दुक्ष विपक्ष विपदक्ष दक्ष राक्षस दीक्ष तक्षण मोक्षद विरूपाक्ष सुंदर वक्षधृत रुद्राक्ष देवाध्यक्ष विपक्षण क्षम शुभ मंगलं गिरिजांबिका संगा करुणातरंगा मदन मदहर सांब शिवलिंगा मल्लिकार्जुन सर्व सर्वेशा कैलासवासा महिष वैभव पाप शयनाशा ఎల్ల వేళల యుల్లమున విలసిల్లి భక్తుల ప్రేమ పూజలు చల్లగా గురుమయ్య మదిరంగిల్లగా విశ్వేశ్వరత శివ మంగళం గిరిజాంబికా సంగా కరుణాంతరంగా మదన మదహర సాంబ శివలింగా మదన మదహర సాంబ శివలింగా మదన మదహర సాంబ శివలింగా ఉమా కాంతాయ కాంతాయ सुंदरेशाय देवाय सर्वमंगल रूपाय श्रीनगेन्द्र निवासिने गंगाधराय देवाय मल्लिनाथाय मंगलम हर नमः पार्वती पतये सुब्रह्मण्येश्वर महाराज की